इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेशस्य विशाखापत्तनम इति स्थले 2 लक्षकोटिरूप्यकाणां विविध विकास परियोजनानाम् उद्घाटनं विधाय राष्ट्राय च समर्पयिष्यति। ओडिशायाः भुवनेश्वर नगरे प्रवासी भारतीय दिवस सम्मेलनस्य उद्घाटनावसरे विदेशमन्त्री डॉ एस जयशंकरः अवोचत् यत् भारतम् आधुनिक समावेशी प्रगतिशील समाजस्य निर्माणाय दीर्घकालिक समाह्वानानां समाधानदिशि प्रशस्तं वर्तते। एकं राष्ट्रम् एकं निर्वाचनम् इत्यनेन सम्बद्धं विधेयकद्वयम् उद्दिश्य संयुक्त संसदीय समितेः प्रथमोपवेशनम् अद्य राजधान्यां नवदिल्ल्यां समायोजितम्। बांग्लादेशस्य आव्रजन पारगमनानुमति विभागेन अपदस्थ प्रधानमन्त्रिणः शेख हसीनायाः पारगमनानुमति पत्रं निरस्तीकृतम्। अपि च बैडमिण्टन स्पर्धायां भारतस्य ध्रुव कपिला तनिषा क्रेस्टो इत्यनयोः युगलं क्वालालम्पुर नगरे मलेशिया ओपन इति स्पर्धायाः मिश्रित युगल वर्गे प्रागुपान्त्यचक्रे प्रविष्टम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेशस्य विशाखापत्तनम इति स्थले 2 लक्षकोटिरूप्यकाणां विविध विकास परियोजनानाम् उद्घाटनं कृत्वा राष्ट्राय च समर्पयिष्यति। श्रीमोदी विशाखापत्तनस्थलं निकषा पुडी मढाका इत्यत्र अत्याधुनिकस्य एनटीपीसी ग्रीन एनर्जी लिमिटेड इत्यस्य ग्रीन हाइड्रोजन हब इत्यस्याः परियोजनायाः आधारशिलां स्थापयिष्यति। राष्ट्रिय हरित हाइड्रोजन अभियानस्यान्तर्गतं प्रथमं तावत् एतत् ग्रीन हाइड्रोजन हब इति भविष्यति। अस्याः परियोजनायाः कृते 85,00,000,000 निवेशः करिष्यते। प्रधानमन्त्री रेलमार्ग सम्बद्धानां नैकासां परियोजनानाम् अपि आन्ध्रप्रदेशे उद्घाटनं शिलान्यासं च करिष्यति। केन्द्रीयो राजमार्ग मन्त्री श्री नितिन गडकरी उक्तवान् यत् गते वर्षे 80,000,000 जनाः राजमार्ग दुर्घटनासु मृत्युम् उपगताः। राजमार्ग सुरक्षा सन्दर्भे सर्वैः राज्यमन्त्रिभिः सह जातस्य सम्मेलनस्य विषये एकं वार्ताहर सम्मेलनं सम्बोधयन् श्री गडकरी उक्तवान् प्रायः 60,000 जनाः शिरस्त्राणं विना वाहन चालन कारणेन दुर्घटनासु मृत्युं प्राप्ताः। तेन इदमपि प्रतिपादितं यत् मृत्यूनां 66% 18तः 34 वयोवर्गीयानां वर्तते। आगम निर्गमनयोः कृते उचित व्यवस्थाभावे विद्यालयानां महाविद्यालयानां पुरस्तात् प्रायः 10,000 बालाः मृत्युं प्राप्ताः। भारतीय विदेशमन्त्री राजनाथ सिंहः मालदीवस्य विदेशमन्त्रिणा मोहम्मद घसान मौमूनेन सह अद्य नवदिल्ली नगरे सम्मेलनं व्यदधात्। सम्मेलनावधौ उभौ मन्त्रिणौ उभयोः देशयोः मध्ये विविध रक्षा विषयेषु यथा सैन्याभ्यास रक्षा प्रायोजनादिषु चर्चां कृतवन्तौ। अस्मिन्नवसरे रक्षामन्त्रिणा उक्तं यत् भारतं निरन्तरं मालदीवस्य सैन्यशक्तेः प्रवर्धनाय साधनानि उपलब्धानि कारयति। India will continue to support Maldives and the Maldives National Defence Force in their capacity building efforts through projects, equipment and training. As a trusted partner and a close friend, I assure you that India will continue to support Maldives on its development needs and the welfare of its people. We hope that under your charge, our defence and security partnership will grow further and contribute towards deeper ties between our two countries. मालदीवस्य रक्षामन्त्री भारतस्य 3-दिवसीय यात्रायां वर्तते। यात्रावधौ सः गोवा मुम्बय्योः अपि यात्रां करिष्यति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अवोचत् यत् भारतम् आधुनिक समावेशी प्रगतिशील समाजस्य निर्माणाय दीर्घकालिक समाह्वानानां समाधान दिशि अग्रे सरति। तेनोक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः अनुसारं प्रौद्योगिकी परम्परा च अस्यां दिशि समेधितुं मन्त्ररूपे स्तः। डॉ जयशंकरेण उक्तं यत् अस्य लक्ष्यस्य प्राप्तये यूनां भूमिका निश्चितरूपेण महत्वपूर्णा विद्यते। At a time when so many key developments in the world are being shaped by this younger generation, whether we talk of AI or EV, innovation or startup, space or drones, sports, chess, cricket, there is all the more reason to do so. अद्य प्रातः भुवनेश्वरे युव प्रवासी भारतीय दिवस सम्मेलनं सम्बोधयन् विदेशमन्त्री अवदत् यत् भारतेन अमृतकाले विकसित भारतस्य दिशायां यात्रा इदानीमेव समारब्धास्ति। तेनोक्तं यत् अयं प्रयासः प्रायः भावि सन्ततये वर्तते। अस्मिन्नवधौ युवानः अग्रे आगत्य देशस्य नेतृत्वं करिष्यन्ति। प्रोक्तं च यत् प्रशासनं युवसन्ततिं निज प्रयासेषु त्वरताम् आनेतुं समुचित दिशि प्रेरणां प्रदास्यति। At home, we have just started our journey towards Viksit Bharat in the Amrit Kaal. This is an endeavor that is very much about the future generation. After all, it is in this period that they will come to the front ranks of our society and lead our nation. A large part of our efforts is to give the right motivation to the younger generation to accelerate their efforts. विदेशमन्त्रिणा निगदितं यत् यथा परिवर्तनानि जायन्ते तद्दृष्ट्वा इदमपि आवश्यकम् अस्ति यत् वयं प्रवासी भारतीयान् अनवरतं संयोजयितुं प्रयासान् वर्धयामः। अत्रावसरे केन्द्रीय मन्त्री कीर्तिवर्धन सिंहः, पवित्रा मार्गेरिटा, डॉ मनसुख माण्डवीय, रक्षा निखिल खड़से अथ च ओडिसायाः मुख्यमन्त्री मोहन चरण मांझी अपि सम्मेलने उपस्थिताः आसन्। बांग्लादेशस्य आव्रजन पारगमनानुमति विभागेन अपदस्थ प्रधानमन्त्रिणं शेख हसीना इत्येनां समेत्य 97 जनानां पारगमनानुमति पत्राणि निरस्तीकृतानि। यतोहि इमे समेऽपि जनानां बलपूर्वकम् अपहरणे जुलाई मासे सञ्जातासु हत्यासु च कथितरूपेण सम्मिलिताः आसन्। मुख्य परामर्शदः उपसचिवेन अबुल कलाम आजादेन गतसायं ढाकायां संवाददातृ सम्मेलने एतत् विवरणम् उपस्थापितम्। न्यायाधिकरणेन अधिकारिभ्यः शेख हसीना इत्यस्याः अन्येषां च निगडनं विधाय फरवरी मासस्य 12 दिनाङ्कं यावत् प्रस्तोतुम् आदिष्टम्। बांग्लादेशे एकस्य एव परिवारस्य 5 सदस्यान् समेत्य 8 जनाः बॉर्डर गार्ड बांग्लादेश BGB इति आरक्षिबलेन दिनाजपुरे बीरमपुर सिम्नी भारते अवैध रूपेण प्रवेशस्य प्रयासे निगडिताः। ढाका ट्रिब्यून इत्यस्य प्रतिवेदनानुसारं विधि प्रक्रियानुसारं इमे जनाः श्वः दिनाजपुरस्य न्यायालये प्रस्तोष्यन्ते। एकं राष्ट्रम् एकं निर्वाचनम् इत्यनेन सम्बद्धस्य विधेयकद्वयस्य विषये संयुक्त संसदीय समितेः प्रथमोपवेशनम् अद्य राजधान्यां नवदिल्ल्यां समायोजितम्। इदं विधेयकम् आधिकारिकरूपेण 39-तमं संविधान संशोधन विधेयकम् अथ केन्द्रशासित प्रदेश विधि संशोधन विधेयकमिति नाम्ना ज्ञायते। वार्ताहरैः सह संवादे समितेः अध्यक्षः भाजपा दलस्य संसत् सदस्यः च PG चौधरी अवोचत् यत् अद्य प्रथमे दिने सम्बद्ध मन्त्रालयः अस्मिन् विषये विवरणम् अयच्छत्। दक्षिण ऑस्ट्रेलियायाः रोट नेस्ट द्वीपस्य समीपे दुरापन्नायाम् एकस्यां विमान दुर्घटनायां यात्रिणौ एकश्चालकः च मृत्युं प्राप्ताः। बैडमिण्टन स्पर्धायां भारतस्य ध्रुव कपिला तनिषा क्रेस्टो इत्यनयोः युगलम् अद्य प्रातः क्वालालम्पुर नगरे मलेशिया ओपन इति स्पर्धायाः मिश्रित युगल वर्गे प्रागुपान्त्यचक्रे प्रविष्टम्। अनेन शीर्ष युगलेन प्रथमे चक्रे दक्षिण कोरिया दलं 21-13, 21-14 इति अंकान्तरालेन पराजितम्। इति वार्ताः।